ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं चागतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीवत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्माश्च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदकालो यमः सोमो ह्यपाम्पतिः पितरो वसवसाध्या यश्विनौ मरुतो मनुः वायुर्वही प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्येतादिवाकरः हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मन्थनशम्भुत्वष्टा मार्ताण्डांशुमान् हिरण्यगर्भा शिशिरा तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनाथः समो भेदी ऋग्यजुस्सामपारगः घनावृष्टिरपामित्रो विन्ध्यवीधिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गळ सर्वतापनः कविर्विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशान्यच्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय विमातने कृतघ्नघ्नाय देवाय ज्योतिषां नमः तप्तचामीकराभाय वह्ने विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभु
पायत्येष तपत्येष वर्षतेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवैश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापस्सु पृष्ठेषु कान्तारेषु बैचुष कीर्तयत्पुरुषः कश्चिन्नावशीधति राघव पूजयस्वैनमेकाग्र देवदेवं जगत्पतिम् एतत्त्रिगुणित्वं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगामा च यथागतम् एतश्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षामवाप्तवान् तीराचम्या शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृत्वात्मा युद्धाय समुपगतं सर्वयत्येन महता वधे तस्य द्रुतोऽभवत् हत रविरवदनिरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपति समक्षं विदित्वा सुरगणा मध्यगतो वचस्परेति